नमस्कार मित्राणि, शुभसन्ध्या। तो महाकवि कालिदासद्वारा विरचितं रघुवंशमहाकाव्यस्य सम्पूर्णं सारांशम् एकस्मिन् वीडियो मध्ये एव चर्चां कुर्मः। एतत् सत्रं यदस्ति तद् RST निमित्तम् अर्थात् रेगुलर् हैस्कूल् टीचर् निमित्तं ये सिद्धतां कुर्वन्ति तेषां कृते, SSB परीक्षानिमित्तं ये सिद्धतां कुर्वन्ति तेषां कृते, पुनश्च EMRS एकलव्यविद्यालयस्य परीक्षानिमित्तं ये सिद्धतां कुर्वन्ति, पुनश्च संस्कृत BEd परीक्षानिमित्तं ये सिद्धतां कुर्वन्ति तेषां सर्वेषां कृते एतत् सत्रं किं भवति, अत्यन्तं महत्त्वपूर्णं भवति। सत्रे अस्माभिः एव अद्य चर्चा करणीया भवति एव रघुवंशमहाकाव्यस्य सम्पूर्णं सारांशमेव। वयं तु जानीमः एव पदत्रयम् आधारीकृत्य कालिदासः स्वकीयं काव्यस्य रचनाम् आरम्भं करोति। तत्र पदत्रयं भवति अस्ति, कश्चित्, वाग्विशेषः इति। अस्ति इति पदम् आधारेण एव कुमारसम्भवम् इति महाकाव्यस्य रचना भवति। तथैव कश्चित् इति पदम् आधारीकृत्य मेघदूतखण्डकाव्यस्य अथवा गीतिकाव्यस्य रचना भवति। तद्वत् एव वाक् इति पदम् आधारीकृत्य कालिदासः रघुवंशमहाकाव्यस्य रचना आरम्भं करोति एव। तर्हि आगच्छन्तु अद्य चर्चां कुर्मः रघुवंशमहाकाव्यस्य सम्पूर्णं सारांशं पश्यामः एव। ततः पूर्वं ये केपि नूतनाः सन्ति सब्स्क्रैब् आदिकं तु कर्तुं सम्भवन्ति। तेन सह भवन्तः यदि नियुक्तिसम्पर्कीयसूचनाः प्राप्तुम् इच्छन्ति तर्हि भवन्तः इन्स्टाग्राम् मध्ये अनुकरणं कुर्वन्तु, पुनश्च टेलिग्राम् मध्ये अपि प्रविशन्तु। ततः एतस्य PDF अपि भवन्तः एतद् वीडियो अनन्तरमेव प्राप्तुम् अर्हन्ति एव। तर्हि आरम्भं कुर्मः। पश्यामः चेत् एतद् वास्तविकरूपेण किमस्ति, एतदेकं महाकाव्यं भवति एव। महाकाव्यस्य यानि यानि लक्षणानि भवेत् तानि सर्वाणि लक्षणानि अपि अत्र नाम किं सन्निहितानि सन्ति। यथा महाकाव्य सर्गेषु बद्धः भवेत् एव, अत्र सर्गसङ्ख्या 19 भवति। पुनश्च महाकाव्य पद्यमयं भवेत्, पद्यद्वारा अपि अस्ति। अत्र एकः नायकः भवेत् यः धीरोदत्तः भवेत्, तदपि लक्षणम् अस्ति। पुनश्च एकवंशस्य बहवः नृपाः अपि भवेत्, तदपि अत्र उल्लेखः भवति। यथा अत्र इक्ष्वाकुवंशस्य राजा भवति दिलीपः, रघुः, पुनश्च अजः, एवं प्रकारेण सम्पूर्णवंशे अपि सर्वेषां विषये अपि प्रसिद्धराजानां विषये अपि अत्र वर्णनं भवति। अर्थात् महाकाव्यस्य यानि यानि लक्षणानि आवश्यकानि सन्ति तानि लक्षणानि अपि अत्र सन्ति एव। रचनाकारकः भवति महाकवि कालिदासः। कालिदासस्य विषये अधिकं चर्चां न करोमि। तस्य यथा वयं जानीमः एव सप्तकृतयः, यत्र महाकाव्यद्वयं, खण्डकाव्यं द्वयं, नाटकत्रयम्। इत्युक्ते महाकाव्यद्वयम् इत्युक्ते एकमस्ति कुमारसम्भवं यत्र 17 सर्गाः सन्ति, पुनश्च रघुवंशं यत्र 19 सर्गाः सन्ति। तद्वदेव नाटकत्रयम् अर्थात् विक्रमोर्वशीयं, मालविका अग्निमित्रं, पुनश्च अभिज्ञानशाकुन्तलं। तद्वदेव खण्डकाव्यद्वयं यथा ऋतुसंहारः, पुनश्च मेघदूतम्। एवं प्रकारेण तस्य सप्तकृतयः प्रसिद्धाः सन्ति एव। अत्र एतस्मिन् महाकाव्ये यदि पश्यामः चेत् अत्र सर्गसङ्ख्या भवति 19 इति। कदाचित् प्रश्नः आगच्छति एव रघुवंशमहाकाव्यस्य सर्गसङ्ख्या किम् इति अथवा कति इति। तत्र भवन्तः निस्सन्देहेन नाम किम् उपस्थापयितुं शक्नुवन्ति। अत्र 19 सर्गाः सन्ति इति। पुनश्च रघुवंशे किम् वर्णितम् अस्ति न 29 राजानां विषये अत्र वर्णनं भवति एव। रघुवंशमहाकाव्ये 29 ये राजाः सन्ति तेषां विषये अत्र प्रमुखरूपेण वर्णनं भवति एव। अत्र रघुवंशे एव प्रथमराजा कः भवति, प्रथमराजा भवति दिलीपः। अन्तिमराजा कः भवति, अन्तिमराजा भवति अग्निवर्णः इति। राजा दिलीपः अस्ति अत्र, पुनश्च तस्य पत्नी अस्ति सुदक्षिणा। एतयोः विषये एव प्रारम्भिकसमये भवति वर्णनं। एते किं कुर्वन्ति, वास्तविकरूपेण दम्पती नन्दिन्याः सेवा आरम्भं कुर्वन्ति एव। नन्दिनी धेनुः सेवा एव एते कुर्वन्ति। नन्दिनी धेनुः का अस्ति, एतस्य विषये अपि अग्रे चर्चां कुर्मः एव। रघुवंशस्य अपरनाम यदि कदाचित् प्रश्नः आगच्छेत् चेत् भवन्तः तत्र लिखितुं सम्भवन्ति। रघुवंशस्य अपरनाम आसीत् इक्ष्वाकुवंशः इति। इत्युक्ते रामचन्द्रस्य वंशस्य अपरनाम अपि आसीत् इक्ष्वाकुवंशः इति। अतः एतत् सर्वं किञ्चित् स्मरणे स्थापयन्तु। एतत् महाकाव्यमस्ति, सर्गसङ्ख्या अस्ति 19। प्रमुखरूपेण रघुवंशे एव किम् अस्ति, 29 राजानां विषये वर्णनं भवति। केषुचित् स्थानेषु 31 इत्यपि लिखितं भवति। अतः एतदपि किञ्चित् स्मरणे स्थापयन्तु। प्रथमराजा अस्ति दिलीपः, अन्तिमराजा अस्ति अग्निवर्णः इति। दिलीपस्य पत्नी का इत्युक्ते सुदक्षिणा भवति एव। एतस्य मङ्गलाचरणं यदि वयं पश्यामः, एतस्य मङ्गलाचरणं भवति नमस्कारात्मकमङ्गलाचरणम्। एतदपि भवन्तः अवगच्छन्तु, स्मरन्तु, स्मरणे स्थापयन्तु। कदाचित् प्रश्नः आगच्छति रघुवंशमहाकाव्यस्य मङ्गलाचरणं कीदृशं मङ्गलाचरणं। रघुवंशमहाकाव्यस्य मङ्गलाचरणं यद् भवति तद् भवति नमस्कारात्मकमङ्गलाचरणं। कस्मै नमस्कारः भवति इत्युक्ते
पार्वती पुनश्च परमेश्वर ईश्वर पार्वती एतयोः कृते नमस्कारः गच्छति एव। किमस्ति एकवारं मङ्गलाचरणं पठामि भवन्तः स्मरणे स्थापयन्तु। भागार्थविभ सम्पृक्तौ भागार्थो प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अत्र पार्वती पुनश्च परमेश्वर ईश्वर एतयोः कृते एव किं भवति प्रणामः एव गच्छति एव, नमस्कारः एव गच्छति एव। पुनश्च अत्र वाक् इति पदम् आधारीकृत्य एव किम् आसीत् महाकाव्यं भवति। अतः प्रथमपदमपि भवन्तः द्रष्टुमर्हन्ति वाग् इति अस्ति एव। कदाचित् अत्र प्रश्नः आगच्छति रघुवंशमहाकाव्ये श्लोकसङ्ख्या कति इति। रघुवंशमहाकाव्यस्य श्लोकसङ्ख्या भवति 69 अधिक 1500 69 अधिक 1500 इत्युक्ते 1569 एतावत् श्लोकाः रघुवंशमहाकाव्ये वर्तन्ते एव। यथा यावत् अहं स्मरामि प्रथमसर्गे प्रायः 95 परवर्ती सर्गे 70 एवं प्रकारेण तत्र श्लोकसङ्ख्या भवति। प्रायः ये तु 90 सर्गाः सन्ति अतः एवं प्रकारेण श्लोकसङ्ख्या किमस्ति 1569 एवं प्रकारेण 69 अधिक 1500 एतावत् श्लोकाः तत्र सन्ति एव। परवर्ती समये भवन्तः द्रष्टुमर्हन्ति प्रायः एतस्मिन् महाकाव्ये 11 छन्दानां प्रयोगः भवति। एतदपि स्मरणे किञ्चित् स्थापयन्तु, कदाचित् प्रश्नः अपि आगच्छति महाकाव्ये रघुवंशे महाकाव्ये कति छन्दानां प्रयुक्तः भवति। रघुवंशमहाकाव्ये मुख्यरूपेण 11 छन्दानाम् एव प्रयोगः भवति। यथा अनुष्टुप्, इन्द्रवज्र, उपजाति, उपेन्द्रवज्र, औपछन्दिक, त्रोटक, द्रुतविलम्बित, पुष्पिताग्र, पहर्षिणी, मंजुभाषिणी, मत्तमयूरः, मंदाक्रांता, मालिनी, रथोद्दाता, वंशस्ति अत्र वांसस्ति इत्यभवत् एव, वसन्ततिलक, वैतालीय, शार्दूलविक्रीडित, शालिनी, स्वगता पुनश्च हरिणी एवं प्रकारेण 11 छन्दानां प्रयुक्तः भवत्येव। इदानीं रघुवंशमहाकाव्यस्य संक्षिप्तं पश्यन्तु। रघुवंशं किं भवति कालिदासस्य अन्य एक अनुपमा कृतिः अस्ति। इत्युक्ते यत् सप्तकृतयः तत्र प्रसिद्धाः सप्तकृतयः सन्ति, तासु सप्तप्रसिद्धाः कृतिषु कालिदासस्य एषा किम् अस्ति एका अन्य एक अनुपमा कृतिः भवति एव। अत्र सर्गसङ्ख्या अस्ति 90। मुख्यरूपेण यदि पश्यामः चेत् तत्र रसस्य कस्य रसस्य प्रयोगः इत्युक्ते शृङ्गाररसस्य एव प्रयोगः भवति एव। वैदर्भिरीतिः कवि भवति, पुनश्च कौशिकवृत्तिमाधुरीगुणः अपि अत्र वर्तते एव। मुख्यरूपेण सूर्यवंशी अर्थात् कदाचित् अपि प्रश्नः भवति इक्ष्वाकु रघुवंशस्य अन्य नाम किम् आसीत् इक्ष्वाकुवंश, अपरपि एक नाम आसीत् भवति सूर्यवंश। इत्युक्ते सूर्यवंशीय राजानां विषये अत्र वर्णनं भवति एव। कति संख्या न 29 राजानां विषये अत्र रघुवंशे महाकाव्ये 29 सूर्यवंशीय राजानां विषये अत्र वर्णनं भवति एव। ते के च ते इत्युक्ते ते प्रारम्भिकसमये आगच्छति दिलीप परवर्ती समये भवति रघु अनन्तरम् अस्ति अजः, अजस्य पुत्रः अस्ति दशरथः, दशरथस्य पुत्रः अस्ति रामः, रामस्य पुत्रः भवति कुशः। इत्युक्ते प्रथमसर्गतः 16 सर्गपर्यन्तं भवन्तः एतेषां विषये वर्णनम् अधिकाधिकं भवन्तः द्रष्टुं शक्नुवन्ति एव। प्रथम द्वितीय तृतीय एवं प्रकारेण यत्र अधिकाधिकं दिलीपस्य वर्णनं भवति, परवर्ती समये रघुपराक्रमविषये वर्णनं भवति। अजस्य विषये तथा नास्ति, तथापि सप्तमे अष्टमे सर्गे प्रायः अजस्य विषये वर्णनं भवति। अष्टमे अजो विलापः अस्ति। परवर्ती समये नवमे दशरथस्य पुत्रीष्टियज्ञः, पुनश्च दशमाध्याये दशमसर्गे एव रामस्य वर्णनं भवति। रामस्य प्रमुखरूपेण दशमतः 15 अथवा 16 पर्यन्तं गच्छति। 16 कुशस्य विषये वर्णनं भवति। एवं प्रकारेण अधिकाधिक दिलीप, रघु, पुनश्च अजः, दशरथ, कुश एतेषां विषये अधिकरूपेण चर्चा भवति। परवर्ती समय यथा अतिथि, निषध, नल, नभ, पुंडरीक, क्षमधन्वा, दैवानिक, अहिनगु, परिपात्र, शील, उन्नाघ, वज्रनाभ, संख्यण, द्युतिष्ठाश्च, विश्वसः, हिरण्यनाभ, कौसल्य, वहिष्ठ, पुत्र, पुष्य, ध्रुवसन्धि, सुदर्शन, अग्निवर्ण। अन्तिमः राजा भवति अग्निवर्ण। अन्तिमे 90 सर्गे एतस्य विषये संक्षेपेण वर्णनं भवति एव। अतः अधिकाधिकं पश्यामः चेत् कस्य विषये अत्र वर्णनं भवति न दिलीपः, रघु, अज, दशरथ, राम, कुश एतेषां विषये अधिकाधिकं वर्णनं भवति एव। अग्रे पश्यामः रघुवंशस्य प्रथमसर्गे। इदानीं सर्गाणां विषये चर्चां कुर्मः एव। यतोहि 90 सर्गाः सन्ति, कस्मिन् सर्गे किम् अस्ति, कस्मिन् सर्गे कस्य विषये वर्णनं भवति एतत् सामान्यरूपेण द्रष्टव्यं भवति एव। रघुवंशस्य प्रथमसर्गे यदि वयं पश्यामः अत्र सूर्यवंशस्य सामान्यरूपेण परिचयः दीयते एव। परवर्ती समये किं भवति रघुवंशीयराज्ञा गुणावली अत्र वर्णनं भवति एव।
प्रारम्भिकसमये सूर्यवंशस्यैव सामान्यपरिचयः भवति। परवर्तिसमये रघुवंशीय राजानां यत्र गुणावलिवर्णनं भवत्येव। सूर्यवंशे दिलीपनाम्ना पराक्रमी राजा भवति, तस्य पत्नी भवति सुदक्षिणा। एतदपि स्मरणे स्थापयन्तु। सूर्यवंशे अथवा इक्ष्वाकुवंशे अथवा रघुवंशस्य एकः पराक्रमी राजा भवति, यस्य नाम अस्ति दिलीपः। तस्य पत्नी भवति सुदक्षिणा इति। एतत् नाम स्मरणे स्थापनीयं भवति एव। पत्नी सुदक्षिणा निसन्तानहेतु तौ दुःखितौ भूत्वा कुलगुरुवसिष्ठाश्रमं गतवान्। एतदपि स्मरणे स्थापनीयं। तेषां कुलगुरु कः आसीत्? कुलगुरु आसीत् वसिष्ठः इति। वसिष्ठ कस्य कुलगुरु आसीत्? न सूर्यवंशस्य एव कुलगुरु आसीत् वसिष्ठः एव। वसिष्ठकुलगुरु किं करोति एव? तदा त्रिकालदर्शी वसिष्ठः सर्वं विज्ञाय कामधेनुः कन्या नन्दिन्याः सेवानिमित्तमेव उपदेशं ददाति। कुलगुरुवसिष्ठ त्रिकालदर्शी भवति। कदाचित् प्रश्नः अपि आगन्तुम् अर्हति, त्रिकालदर्शी कः आसीत्? त्रिकालदर्शी रघुवंशमहाकाव्ये त्रिकालदर्शी कः भवति इत्युक्ते वसिष्ठऋषि। पुनश्च सूर्यवंशस्य कुलगुरु कः आसीत् इत्युक्ते वसिष्ठऋषि। नन्दिन्याः सेवां कर्तुं कः उपदिशति इत्युक्ते कुलगुरुवसिष्ठ एव उपदिशति एव। कामधेनुकन्या का भवति? कामधेनुकन्या भवति नन्दिनी इति। एते सर्वे एव नन्दिन्याः सेवा कर्तुं कः उपदिशति? नन्दिन्याः सेवा कर्तुं कुलगुरुवसिष्ठ एव उपदिशति एव। अतः एते केचन प्रश्नाः सन्ति, अपि स्मरणे अपि भवन्तः स्थापयन्तु एव। किं भवति? यदा सुदक्षिणा पुनश्च दिलीपः वसिष्ठस्य समीपं गच्छन्ति, तस्मिन् समये कुलगुरुवसिष्ठ किं करोति? कामधेनुः कन्या नन्दिन्याः एव सेवां कर्तुमेव उपदेशं ददाति एव। अनन्तरमेव किं भवति? नन्दिन्याः सेवामपि कर्तुमपि राजाम् आरम्भं करोति। परवर्तिदिवसे एव राजा दिलीपः पुनश्च सुदक्षिणा मिलित्वा एव तत्र वसिष्ठाश्रमे एव रात्रियापनं कृत्वा एव तत्र किं नन्दिन्याः सेवाम् आरम्भं कुर्वन्ति एव। द्वितीयसर्गे यदि पश्यामः चेत् नन्दिन्याः सेवाविषये वर्णनं भवति। परदिवसे प्रभाते राज्ञा सुदक्षिणा नन्दिन्याः पूजां कृतवती। पुनश्च द्वितीयसर्गे यदि पश्यामः चेत् द्वितीयसर्गे श्लोकसङ्ख्या भवति 75। एतत् स्मरणे किञ्चित् स्थापयन्तु। प्रथमसर्गे इदानीं समाप्तं। प्रथमसर्गे के विषयाः सन्ति इति कदाचित् प्रश्नः भवति। प्रथमसर्गे मुख्यरूपेण सूर्यवंशीय राजानां विषये वर्णनं, पुनश्च दिलीपः, पुनश्च सुदक्षिणा निसन्तानकारणात् एव वसिष्ठनिकषगमनं, पुनश्च तत्र एव वसिष्ठस्य आदेशेन उपदेशेन एव नन्दिन्याः सेवाम् आरम्भविषये एव तत्र वर्णनं भवति एव। द्वितीयसर्गे एव किं भवति? नन्दिन्याः सेवाविषये वर्णनं भवति। परस्मिन् दिवसे एव सुदक्षिणा नन्दिन्याः पूजां करोति। अनन्तरमेव दिलीपः तां नीत्वा एव वनं प्रति गच्छति एव। वने निष्ठया भक्त्या च नन्दिन्याः सेवां विधिमित्यादि सम्पादयति। सायङ्काले पुनश्च पत्न्या साकम् आश्रमं प्रति प्रत्यावर्तनं कुर्वन्ति एव। एवं प्रकारेण प्रायः 21 दिनानि तेषां गमनं भवति एव। किं भवति? यदा ते नन्दिन्याः सेवां कुर्वन्ति, बहु उत्साहेन तेषां सेवां कुर्वन्ति। एवं प्रकारेण कति दिनानि व्ययः भवति इत्युक्ते 21 दिनानि तेषामेव व्ययं भवति एव। एवं 21 दिनानाम् एव व्ययः अनन्तरमेव 22 दिवसे किं भवति? नन्दिनी उभयोः परीक्षां कर्तुम् इच्छति। अतः सः किं करोति? यदा राजा दिलीपः हिमालयस्य शोभां पश्यति, तस्मिन् समये एव नन्दिनी किं करोति? एकः सिंहः नन्दिनीम् आक्रमयति एव। नन्दिन्याः चित्कारेण राजा प्रकृतिस्थो भूत्वा आक्रमणकारिणं सिंहं पश्यति। सिंहोऽपि मनुष्यभाषया एव उक्तवान् यत् नन्दिनी तस्य खाद्यरूपेण आगता, अतः सः तां खादिष्यति इति। इत्युक्ते द्वितीयसर्गस्य किं भवति? प्रारम्भिकसमये नन्दिन्याः सेवाविषये वर्णनं भवति। 21 दिनानि एवं सेवां कुर्वन् 22 दिवसे नन्दिनीं प्रति एव एकः सिंहः आक्रमणं करोति। तस्मिन् समये किं भवति? यः किमस्ति दिलीपः किञ्चित् विचलितः भवति। सिंहं वदति एनां त्यजतु इति। तदा सः वदति एषः खाद्यरूपेण अत्र आगतः, अतः अहम् एतां खादिष्यामि इति। तस्मिन् समये एव किं भवति? कर्तव्यविमूढः राजा सिंहः उक्तवान् यत् सः नन्दिनीं विहाय राजानं खादतु इति। तदा सः वदति एव नन्दिनीं त्यजतु, नन्दिनीं त्यक्त्वा एव किं कर्तुं मां खादतु इति। तस्मिन् समये एव किं भवति? राजा सिंहाय खाद्याय समर्पितवान्। तदा आकाशात् एव पुष्पवृष्टिः भवति। परवर्ती समये नन्दिनी प्रीता जाता, वरं याचनं कर्तुम् उक्तवती। राजा पुत्रार्थं प्रार्थितवान्, कामधेनुः सन्तुष्टः भूत्वा वरप्रदानम् अकरोत् एकम्। इत्युक्ते यतोहि नन्दिनी धेनुः किम् अस्ति?
कामधेनु कन्या भवति। अतः तत्र किं भवति वास्तविकरूपेण यदा राजा किं वदति सिंहमे मां भवान् भोजनं करोतु इति तस्मिन् समये आकाशात् पुष्पवृष्टिः भवति। परवर्ती समये नन्दिनी प्रीता भवति। अनन्तरं तत्र वरयाचनार्थं वदति। वरयाचनसमये एव राजा किं दिलीपस्य आवश्यकता आसीत् पुत्रस्य एव। अतः तस्मिन् समये एव किं भवति दिलीपः पुत्रविषये वदति। अनन्तरं तत्र किं भवति स पुत्रमपि प्राप्नोति एव। सायंकाले तो आश्रमं प्रति प्रत्यागतवन्तौ। तदनन्तरं राज्ञी सुदक्षिणा गर्भधारणम् अकरोत् एव। एतद् भवति द्वितीयसर्गे 75 श्लोकाः सन्ति। द्वितीयसर्गस्य संक्षेपणम् एकवारं पुनः वदामि। यथा प्रारम्भिकसमये किं भवति द्वितीयसर्गे राज्ञी सुदक्षिणा या अस्ति सा नन्दिन्याः किं पूजार्चनां कृत्वा एव आश्रमतः त्यजति। अनन्तरं दिलीपः तं नीत्वा एव वने भ्रमति। तस्य किं भोजने सहायतां करोति। एवं प्रकारेण 21 दिनानि किं व्ययी भवति। अनन्तरं 22 दिवसे नन्दिनी दिलीपस्य परीक्षां कर्तुम् इच्छति। अतः सा किं करोति सिंहस्य पुरतः सिंहं तम् आक्रमयति। तस्मिन् समये एव दिलीपः कर्तव्यविमूढः भूत्वा एव सिंहं वदति नन्दिनीं त्यक्त्वा मां खादतु इति। अनन्तरमेव कामधेनु इत्युक्ते आकाशात् पुष्पवृष्टिः भवति। अनन्तरमेव नन्दिनी अपि प्रीता भवति। कामधेनु कृपातः एव सुदक्षिणा गर्भवती भवति, गर्भधारणं करोति। एतदासीत् एव द्वितीयसर्गे। तृतीयसर्गे किम् अस्ति? तृतीयसर्गे मूलरूपेण अस्ति तृतीयसर्गे रघुजन्मग्रहणविषये अत्र वर्णनं भवति। तस्य शिक्षाग्रहणानन्तरं सः विभिन्नेषु शास्त्रेषु अपि पारङ्गतः भवति। अत्र श्लोकसङ्ख्या भवति 70। एतदपि स्मरणे स्थापनीयं भवति। तृतीयसर्गस्य श्लोकसङ्ख्या कति इत्युक्ते 70 श्लोकाः सन्ति। यदा दिलीपः सततं किम् अश्वमेधयज्ञं प्रारब्धं करोति तस्मिन् समये एव किं भवति इन्द्र तस्य अपहरणं कृत्वा नयति। UGC नेट् मध्ये मया एकवारं दृष्टं। तत्र प्रश्नः एकः आसीत् एव रघु किं यज्ञं कृतवान् इति। अश्वमेधयज्ञः, विश्वजितयज्ञः अथवा पुत्रेष्ठियज्ञः, एवं प्रकारेण 4 विकल्पाः आसन् एव। अपरम् एकं यज्ञं किम् आसीत् किञ्चित् न स्मरामि। एवं प्रकारेण 4 विकल्पाः आसीत्। अश्वमेधयज्ञः कः करोति, पुनश्च असफलः कः भवति इत्युक्ते दिलीपः भवति। अस्तु, सः किं करोति एव अश्वमेधयज्ञं कर्तुं सः चिन्तयति, प्रारम्भं करोति, किन्तु तस्य अश्व आहरणं कृत्वा एव कः नयति, स्वयम् इन्द्रः नयति। नन्दिन्याः दिव्यदृष्टिबलेन इन्द्रस्य अश्वाहरणं विषयं ज्ञात्वा रघु इन्द्रेण साकं प्रबलं युद्धं करोति। किन्तु युद्धे किं भवति, रघु पराजितं भवति, इन्द्रतः आशीर्वचनमपि प्राप्नोति। राज्यभागस्थानात् पित्रा सम्राट् रूपेण अभिलाषितः परवर्ती समये दिलीपोऽपि सुदक्षिणा सह वानप्रस्थ आश्रमं गच्छति एव। इत्युक्ते प्रारम्भिकसमये किं भवति, युद्धं भवति, युद्धे सः पराजितः भवति। परवर्ती समये सः सम्राट् रूपेण तत्र अयोध्यायाः सम्राट् भवति। अनन्तरमेव दिलीपः पुनश्च सुदक्षिणा वानप्रस्थ आश्रमं गच्छन्ति एव। एतदासीत् तृतीयसर्ग इति। इत्युक्ते तृतीयसर्गे किम् आसीत्, मूलरूपेण अश्वमेधयज्ञः, तत्र अश्वमेधयज्ञस्य असफलता, पुनश्च इन्द्रेण सह रघु पराक्रम इत्युक्ते युद्धविषये वर्णनं भवति। 70 श्लोकाः सन्ति एव। पुनश्च रघु सम्राट् रूपेण अयोध्यायाः भवति एव। चतुर्थसर्गे उत्तमरूपेण राज्यशासनं कृत्वा प्रजाहितकारिणि कार्याणि अपि अनुष्ठितवान्। विश्वविजयं कृत्वा विश्वजित् यज्ञस्य अपि आयोजनं कृत्वा ब्राह्मणेभ्यः बहु धनानि प्रदत्तवान् एव। चतुर्थसर्गे रघु किं रघु विश्वजित् यज्ञस्य आयोजनं करोति। प्रश्नः कदाचित् भवितुमर्हति, विश्वजित् यज्ञस्य आयोजनं कः करोति इति। विश्वजित् यज्ञस्य आयोजनमेव चतुर्थसर्गे रघुद्वारा भवति। पञ्चमसर्गे कुबेरस्य अनुग्रहात् कौश्चाय 14 कोटि सुवर्णमुद्राणि अपि प्राप्नोति। अनन्तरं रघुः पुत्रः अजायतः क्रमशः स यौवनावस्थां प्राप्तवान्। पुनश्च इन्दुमत्याः स्वयंवरार्थं विदर्भनगरीं प्रस्थितवान्। पञ्चमसर्गे कुबेरतः एव किं 14 कोटि सुवर्णमुद्रान् प्राप्तिविषये वर्णनम् अस्ति। पुनश्च रघुपुत्र अजस्य जन्मवृत्तान्तं वर्णनं भवति। पुनश्च इन्दुमत्याः सह विदर्भनगरीम् एव स्वयंवरार्थमेव अजस्य गमनम् एतेषु विषयेषु वर्णनं भवति एव। अग्रे पश्यामः। षष्ठसर्गे अजस्य विवाहः इन्दुमत्या साकं भवति। सप्तमसर्गे अन्यराज्ञैः सह युद्धं कृत्वा सम्मोहनाख्येन पराजितमपि भवति।
पर अपर अनन्तरमेव स्वराज्यं प्रति इन्दुमत्या साकं प्रत्यावर्तनविषये वर्णनं भवति। परवर्ती समय अष्टमसर्गे रघुः देहान्त पुनश्च अज पुनश्च इन्दुमती एतयोः गर्भात् एव कस्य जन्म भवति दशरथस्य जन्म भवति। इन्दुमत्याः विच्छेदहेतुः अजविलापमपि अष्टमसर्गे वर्णनं भवति। गुरु आदेशात् राज्यशासनं कृत्वा अनन्तरं स्वर्गारोहणमपि अजः करोति एव। इत्युक्ते चतुर्थसर्ग तृतीयसर्गतः प्रमुखरूपेण पर्यन्तं किं भवति पञ्चमसर्गपर्यन्तं तृतीयचतुर्थपञ्चम अजस्य विषये षष्ठसप्तम अष्टम क्षम्यतां तृतीयचतुर्थपञ्चम रघुविषये षष्ठसप्तम अष्टम अजस्य विषये प्रमुखरूपेण वर्णनं भवति एव। एवं प्रकारेण अग्रेपि भवन्तः द्रष्टुं शक्नुवन्ति। नवमसर्गे प्रबलपराक्रमी राजा दशरथो अयोध्यायाः राजा आसीत्। मृगे अवसरे सः भ्रमवशतः श्रवणकुमारं विषये वर्णनं भवति। पुनश्च तस्य अन्धपितरौ दशरथम् अभिसप्तवन्तौ एतदपि तत्र वर्णनं भवति। दशमसर्गे पुत्रेष्टयज्ञस्य एव विषये अत्र वर्णनं भवति। पुनश्च रामलक्ष्मण भरतशत्रुघ्न एतेषां जन्म अपि वृत्तान्तं तत्र दशमसर्गे वर्णनमस्ति। ततः आरम्भः भवति रामचन्द्रस्य एव प्रशंसा एव। एकादशसर्गे विश्वामित्रेण सह रामलक्ष्मणौ वनं गत्वा ताडका सुबाहु मारीच प्रभृतीनां राक्षसानां हतवन्तौ एतदपि वर्णनं भवति। केचन किं स्मरणधातव्य अंशाः सन्ति। पुत्रेष्टयज्ञस्य विषये कस्मिन् सर्गे वर्णनं भवति पुत्रेष्टयज्ञविषये दशमसर्गे वर्णनं भवति। तथैव विश्वामित्रेण सह वनगमनविषये कस्मिन् सर्गे वर्णनं भवति इत्युक्ते एकादशसर्गे भवति। तथैव अहल्याशापात् किमपि श्रीरामचन्द्र अपि अहल्यामपि शापात् अपि मोचनं करोति। पुनश्च जनकपुरीं गत्वा तत्र शिवधनुं भग्नं कृत्वा सः विजयी भवति। रामसीतायाः विवाहविषये अपि तत्रैव एकादशसर्गे वर्णनं भवति। प्रत्यावर्तनकाले परशुरामस्य गर्भभग्न अपि विषये अपि वर्णनं भवति। इत्युक्ते एते सर्वे केचन चिन्तनीयाः अथवा स्मरणीयविषयाः सन्ति। एकादशसर्गस्य सारांशः इत्युक्ते रामस्य विवाहः, पुनश्च वने सुबाहु मारीच एतेषां वधः, पुनश्च अहल्यायाः शापतः मुक्ति। पुनरेकवारं वदामि, सुबाहु मारीच एतेषां वधः, पुनश्च अहल्यायाः शापतः मुक्ति, रामस्य विवाहः, पुनश्च परशुरामस्य गर्भभग्न। एतेषु विषयेषु एव तत्र एकादशसर्गे वर्णनं भवति। द्वादशसर्गे पितृसत्यपालनपूर्वकं 14 वर्षाणि वनं श्रीरामचन्द्रलक्ष्मणेन सह गच्छति। तत्र सीताहरणं रावणादिवधम् इत्यादि अपि तत्र वर्णनं भवति। द्वादशसर्गे इति स्मरन्तु 14 वर्षाणां तत्र वनगमनं, पुनश्च लक्ष्मणेन सह वनगमनं, सीतायाः हरणं, रावणवध इत्यादि विषये अपि तत्र वर्णनं भवति। त्रयोदशसर्गे रामचन्द्रस्य लङ्कां प्रति पुनश्च प्रत्यावर्तनं विषये वर्णितं भवति। चतुर्दशे रामचन्द्र पुनश्च लक्ष्मण गङ्गानदीतटे किं भवति सीतायाः परित्यक्तविषये वर्णनं भवति। इत्युक्ते रामचन्द्रस्य निर्देशेन लक्ष्मणः सीतां यदा त्यजति कुत्र गङ्गानदीतटे वाल्मीकि आश्रमे, तत् चतुर्दशसर्गे अस्ति। पञ्चदशसर्गे शत्रुघ्न लवणासुरस्य वध, अश्वमेधयज्ञः, लवकुशयोः रामायणज्ञान, लवकुशयोः परिचयप्राप्ति, सीतायाः वसुधायाम् अन्तर्हित इत्यादि विषयेषु पञ्चदशसर्गे वर्णनं भवति। एतदपि स्मरणे स्थापयन्तु। किं भवति एकवारं पुनश्च वदामि। एकादशसर्गे सीताविवाहः भवति। द्वादशसर्गे सीतायाः हरणं पुनश्च रावणवधः। त्रयोदशसर्गे अयोध्यां प्रति आगमनं। चतुर्दशसर्गे सीतायाः परित्यक्तविषयः। पञ्चदशसर्गे किम् एतद् भवति रामायणस्य गानं, लवकुशयोः परिचयप्राप्ति, अश्वमेधयज्ञे एतेषु विषयेषु वर्णनं भवति। षोडशसर्गे कुशवती राज्यं कुशः शासितवान्। श्रीहीनम् अयोध्यां दृष्ट्वा अयोध्यां प्रति शासनं कृत्वा अयोध्यां श्रीमन्तं कृतवान्। कुशकुमुदयोः विवाहः इत्यादि विषये वर्णनं भवति। यथा रामस्य ज्येष्ठपुत्रः कुशः भवति, कुशः किं करोति वास्तविकरूपेण अयोध्यां त्यक्त्वा एव कुशवतीम् इति राज्यमेव कुशः शासनं करोति। यदा रामचन्द्रस्य मृत्युः भवति तस्मिन् समये श्रीहीनम् अयोध्यां दृष्ट्वा सः अयोध्यामपि शासनं करोति। पुनश्च कुशः कुमुदो एतयोः विवाहविषये अपि अत्र वर्णनं भवति एव। परवर्ती समय सप्तदशसर्गः अस्ति, पश्यन्तु। सप्तदशसर्गे कुशकुमुदयोः अतिथीनां पुत्रः जन्म भवति। स अतिथि अपि किं भवति विशिष्टज्ञानी, पुनश्च नीतिशास्त्रज्ञ विशारद अपि भवति। सप्तदशसर्गे एवं प्रकारेण कुशस्य विषये वर्णनमस्ति। षोडश सप्तदश सर्गद्वयं कुशस्य वर्णनम्।
अष्टादशसर्गे अतिथिः अनन्तरम् एकविंशतिराजानां विषये अत्र वर्णनं भवति, इत्युक्ते इतः साक्षात् आरम्भः भवति। सप्तदशसर्गे अन्ये ये सन्ति एकविंशतिनृपाः अथवा राजाः ते राजानां विषये अत्र वर्णनं भवति। अन्तिम नरपतिः भवति सुदर्शनः, यः षड्वर्षीयः सन् सिंहासनम् अधिरूढवान्, इत्युक्ते तत्र अन्तिमः यः राजा भवति, अन्तिमनरपतिः, यस्य नाम अस्ति सुदर्शनः इति, सः षड्वर्षीयः आसीत्, सः सिंहासनम् आरोहणं करोति। नवदशसर्गे सुदर्शनस्य विवाहः, अग्निवर्ण नाम पुत्रस्य जन्मविषये वर्णनं भवति। सः अग्निवर्ण अपि किं भवति, अत्यधिकविलासप्रिय एव भूत्वा राज्यशासनं सुष्ठुरूपेण न चालयति। यदर्थं तस्य किं भवति, मृत्युः अपि अभवत्। तस्य पत्नी अन्तिमसमये किं करोति, राज्यशासनकार्यं सम्यक् रूपेण परिचालयति एव। एतदेव आसीत् किं वास्तविकरूपेण नवदशसर्गाणाम् एव सारांशः एव। किञ्चित् संक्षेपेण वदामि, प्रमुखसर्गविषये वदामि। प्रारम्भिकसर्गेषु तु भवन्तः द्रष्टुं शक्नुवन्ति, प्रथमे सर्गे तु नन्दिन्याः सेवानिमित्तमेव वसिष्ठाश्रमं प्रति गमनं, द्वितीयसर्गे नन्दिन्याः सेवाविषये वर्णनं भवति, तृतीयसर्गे रघुः जन्मवृत्तान्तं वर्णनं भवति। तथैव तेन एव व्याजेन यदि आगच्छामः चेत् अजविलापविषये, अजविलाप कस्मिन् विषये वर्णनम् अथवा कस्मिन् सर्गे वर्णनम् अस्ति इति प्रश्नः भवति। अजस्य विलापविषये कुत्र वर्णनं भवति, अष्टमसर्गे एव वर्णनं भवति। दशमतः पञ्चदशपर्यन्तं रामस्य चरित्रवर्णनं भवति। एतदपि कदाचित् प्रश्नः भवति, रामस्य चरित्रवर्णनं कस्मात् सर्गपर्यन्तम् अस्ति इत्युक्ते तत्र उत्तरं भवति किं, दशमतः पञ्चदशपर्यन्तम् इति। दशमे रामस्य जन्म, एकादशसर्गे सीताविवाहः इत्यादि विषये वर्णनं भवति। पुनश्च द्वादशसर्गे रावणवधः, पुनश्च सीतायाः अग्निपरीक्षा एतयोः विषये वर्णनं भवति। त्रयोदशसर्गे रामभरत एतयोः मेलनं विषये वर्णनं भवति। चतुर्दशसर्गे एव सीतायाः परित्यागः। पञ्चदशसर्गे रामस्य स्वर्गारोहणं। षोडशसर्गे अयोध्यां प्रति प्रत्यागमनं। कस्य प्रत्यागमनम् इत्युक्ते कुशस्य प्रत्यागमनं, न तु रामचन्द्रस्य। रामस्य स्वर्गारोहणं पञ्चदशसर्गे समाप्तं भवति। षोडशसर्गे अयोध्यां प्रति प्रत्यागमनं कुशस्य भवति। एतदासीत् एव रघुवंशस्य एव संक्षेपेण सारांशः एव। केचन प्रश्नाः सन्ति, तत् सामान्यरूपेण वयं पश्यामः एव। रघुवंशे महाकाव्ये कति सर्गाः सन्ति, सर्गसङ्ख्या कति भवति रघुवंशमहाकाव्ये? 17, 16, 19, 18। सम्यक् विकल्पः भवति 19 इति। 19 इत्युक्ते 9 एव। 17 सर्गाः भवन्ति प्रमुखरूपेण कालिदासस्य, कुमारसम्भवस्य इति। अतः एतत् सर्वं स्मरणे स्थापयन्तु। एतत् भवन्तः कामेण्ट् बाक्स् मध्ये वदन्तु, 16 पुनश्च 18। 16 सर्गः कस्मिन् महाकाव्ये अस्ति, 18 सर्गः कस्मिन् महाकाव्ये अस्ति, एतत् भवन्तः कामेण्ट् बाक्स् मध्ये वदन्तु एव। द्वितीयप्रश्नः अस्ति, अजविलापः रघुवंशस्य कस्मिन् सर्गे समुपलभ्यते? अजस्य विलापविषये कस्मिन् सर्गे वर्णनं भवति? अजविलाप इत्युक्ते अजः क्रन्दनं करोति। कस्मिन् सर्गे करोति? अष्टमसर्गे करोति। किमर्थं करोति? यदा अज पुनश्च अजस्य विवाहः इन्दुमत्या सह भवति। विदर्भनगर्याः कन्या आसीत् इन्दुमती। इन्दुमत्याः सह अजस्य विवाहः भवति। विवाहात् परमेव किं भवति, तस्य गर्भात्, इन्दुमत्याः गर्भात् दशरथस्य जन्म भवति। परवर्तिसमये किं भवति, इन्दुमत्या किं देहान्तः भवति, मृत्युः भवति। मृत्युपरमेव अजः विलापः करोति। कस्मिन् सर्गे इत्युक्ते अष्टमे सर्गे। अनन्तरम् अजस्यापि मृत्युः भवति। परवर्ती श्लोक एकः प्रश्नः अस्ति, भागार्थोऽविव सम्पृक्तो भागार्थो प्रतिपत्तेः इति कस्य महाकाव्यस्य प्रथमश्लोकस्य प्रथमपादं भवति? वयं तु जानीमः एव, अत्र संशयः नास्ति। अहं यतो पूर्वमेव उक्तवान् एव, एतत् कस्य महाकाव्यस्य श्लोकमस्ति अथवा मङ्गलाचरणमस्ति इत्युक्ते एतद् भवति रघुवंशस्य महाकाव्यस्य इति। कुमारसम्भवस्य अस्ति उत्तरास्यां दिशि इति भवति कुमारसम्भवस्य। अभिज्ञानशाकुन्तलस्य या सृष्टिः सृष्टुराद्या, तत्र स्तग्धरा छन्दस्य प्रयुक्तं भवति। मेघदूतस्य कश्चित् कान्ता विरह गुरुणा इत्युक्ते एतद् भवति मेघदूतस्य इति। मेघदूतस्य तत्र छन्दः भवति मन्दाक्रान्ता इति। अतः एतदेव आसीत् किं नाम, अद्यतनसत्रमासीत्, यत्र वयं प्रमुखरूपेण रघुवंशमहाकाव्यस्य सारांशं संक्षेपेण एव चर्चां कृतवन्तः एव। एतस्य PDF अपि भवन्तः
एतत् सत्रस्य अनन्तरम् एव भवन्तः टेलिग्राम्तः प्राप्तुम् अर्हन्ति। टेलिग्राम् इत्यस्य लिङ्क् भवन्तः डिस्क्रिप्षन् मध्ये अस्ति। टेलिग्राम् मध्ये प्रविशन्तु। ततः भवन्तः निस्सन्देहेन एव तद् PDF अपि प्राप्तुम् अर्हन्ति। PDF अपि पठित्वा संशयस्य अपि निवारणं कर्तुं शक्नुवन्ति एव। प्रियभाई मित्राणि, पुनः अग्रिमसत्रे मिलामः। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवाद। शुभरात्रि।